इदं मैत्री संस्कृता संस्कृति प्रतिष्ठानं सम्प्रति वार्ताः श्रूयन्तां प्रवाचिका पूर्णिमा मुत्नाळ्। शुभेन्दुः अधिकारी पश्चिम बंगालस्य नूतन मुख्यमन्त्रित्वेन शपथं गृहीतवान्। इत्थं पश्चिम बंगाल राज्ये प्रथमं तावत् भाजपादलस्य प्रशासनं संघटितं जातम्। अवधेयं यत् भाजपादलं विधानसभा निर्वाचनेषु ऐतिहासिकं जयं समर्ज्य तृणमूल कांग्रेस दलस्य 15 वर्षात्मकस्य शासनस्य अन्तं कृतवत्। कोलकाता नगरस्य ब्रिगेड परेड ग्राउंड इति स्थले राज्यपालः आर.एन. रविः श्री शुभेन्दु अधिकारिणं पदगोपनीयतायै प्रतिश्रावितवान्। तेन सह पञ्चान्यैः मित्रभिः मन्त्रिभिः अपि पदगोपनीयतायाः शपथं गृहीतम्। तमिलनाडु राज्ये नूतन सर्वकार रचनायै टीवीके दलेन प्रमाणितं यत् तेषां पार्श्वे 20-100 विधायकानां समर्थनं वर्तते। 34,200 सदस्यानां विधानसभायां बहुमताया 18,100 विधायकाः आवश्यकाः आसन्। चेन्नई नगरे वार्ताहरैः सह भाषमाणः टीवीके दलस्य नेता अधव अर्जुनः अवदत् यत् वीसीके तथैव इंडियन यूनियन मुस्लिम लीग IUML इत्युभाभ्यां दलाभ्यां तस्मै पक्षाश्रयं विना समर्थं प्रदत्तम्। अधुना निर्वाचन 8,100 आसनानि जित्वा टीवीके सर्वबृहत्तम दलत्वेन उद्भूतम्। यद्यपि दलनेता सी जोसेफ विजयः द्वयोः क्षेत्रयोः विजयी जातः, अतः तेन एकं स्थानं परित्यक्तं भविष्यति। येन दलस्य संख्या 7,100 भविष्यति। राष्ट्रीय विधिक सेवा प्राधिकरणं ह्यः सम्पूर्णे देशे एषमः द्वितीय राष्ट्रीय लोक न्यायालयस्य आयोजनं विदधत्। प्राधिकरणस्य सदस्य सचिवः संजीव पाण्डेयः आकाशवाणीं ज्ञापयत् यत् लोक न्यायालये सहमतेः योग्येषु आपराधिक प्रकरणेषु वादश्रवणं विधीयते। अस्य आयोजनस्य उद्देश्यं न्यायालयेषु लम्बित प्रकरणानां सहमत्यानुसारं निस्तारणं वर्तते। विदेश मंत्री डॉक्टर एस जयशंकरः भारत त्रिनिदाद टोबैगो देशानां मितः पारंपरिक संबंधानां प्रशंसाम् अकरोत्। त्रिनिदाद टोबैगो इत्यस्य विदेश तथा कैरिकॉम प्रकरणानां मन्त्रालयस्य समारोहे डॉक्टर जयशंकरेण द्वयोः देशयोः प्रगाढ सांस्कृतिक सम्बन्धानाम् ऐतिहासिकतायाः उल्लेखं कृतम्। भारतस्य त्रिनिदाद टोबैगो अमुना सह परम्परागत रूपेण मैत्रीपूर्णाः सम्बन्धाः वर्तन्ते। प्रधानमंत्री नरेंद्र मोदी अद्य कर्णाटकस्य बेंगलुरु नगरे आर्ट ऑफ लिविंग इत्येतस्य संस्थानस्य 45तमीं वर्षपूर्तिम् उपलक्ष्य आयोजिष्यमाणे समारोहे सहभागितां करिष्यति। श्री मोदी आर्ट ऑफ लिविंग इंटरनेशनल सेंटर इत्यत्र नवनिर्मितं ध्यानमन्दिरम् अपि उद्घाटितवान्। ततः परं प्रधानमंत्री मोदी हैदराबाद नगरे प्रायः 9,900 कोट्यतोप्यधिक रूप्यकाणाम् अनेकासां विकास परियोजनानां शिलान्यासं लोकार्पणं च करिष्यति। प्रधानमंत्री मोदी तत्र हैदराबाद पणजी आर्थिक वीथिकायां राष्ट्रीय राजमार्गस्य चतुर्भागपरस्य निर्माणस्य आधारशिलाम् अपि स्थापयिष्यति। तत्रैव प्रधानमंत्री वारंगस्थले PM मित्रा पार्क इत्येतस्य उद्यानस्य उद्घाटनं करिष्यति। सममेव श्री मोदी हैदराबाद अत्याधुनिक कर्करोगपरं चिकित्सालयम् अपि लोकार्पयेत्। भारतीय रिजर्व बैंक इत्यनेन नियामक निर्देशानां तथा च KYC मानकानां उल्लङ्घनम् उद्दिश्य हिन्दुजा हाउसिंग फाइनान्स सहैव येस बैंक इत्यनयोः उपरि मौद्रिक दण्डः आरोपितः। भारत ऋतुविज्ञान विभागेन आगामी 5 दिवसेषु केरलं राज्यस्य विविध जनपदेषु विद्युत्पातेन प्रचंड वायुना सह अतिवृष्टेः पूर्वानुमानं प्रकटितम्। विभागेन उक्तं यत् राज्यस्य 9 जनपदेषु पीतवर्णीया सञ्चेतना प्रसारिता।
सप्तजनपदेषु अद्य यथावस्थं कार्यान्विता भविष्यति। प्रतिकूलवातावरणस्य कारणात् मत्स्यजीविभ्यः केरल लक्षद्वीप तटेषु गमनपरिहारार्थं परामर्शः प्रदत्तः। यद्यपि कर्णाटक तटेषु मत्स्यग्रहणार्थं तादृशः कश्चन प्रतिबन्धः नास्ति इति वार्ताः। धन्यवादाः। Very